गजेन्द्र उवाच ओ नमो भगवते तस्मै यत एतच्चिदात्मकम् पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन् निदम् यतश्चेदम् येरेदम् य ये इदम् स्वयम् योऽस्मात् परस्माच्च परस्तम् प्रपद्ये स्वयम्भुवम् यस्वात्मनीदम् निजमाय यात्मितम् क्वचित् विभातम् क्वच तत्तिरोहितम् दरीक्षते स आत्ममूलो वधु मा परात्परः कालेन पञ्चत्वमितेषु कृत्स्नशु लोकेषु पालेषु च सर्गहेतुषु तमस्तदासीद्गहनम् गभीरम् यस्तस्य वारेभि विराजते विभुः न यस्य देवा ऋषयः पदम् विदुर् जन्तुः पुनः कोर्हति गन्तुमीरितुम् यथा न तस्याकृतिभिर्विचेष्ट दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदम् सुमङ्गलम् विमुक्तसङ्गामुनयः साधवः चलन्त्य लोकप्रतमवृणम् वने भूतात्मभूतास्तुद समे गतिः न विद्यते यस्य च जन्म कर्म वा न ना नामरूपे गुणदोष एव वा तथापि लोकाप्यय सम्भवाय स्वमाय यातान्नपालमृच्छति तस्मै नमः परेशाय भ्रह्मणे नन्तशक्तये अरूपायोरूपाय नम आश्चर्यकर्मणे नीपाय साक्षिणे परमात्मने नमो गिनाम् विधूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण निवश्चिता नमः कैवल्य नाथाय नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यम् सर्वाध्यक्षाय साक्षिणे पुरुषाय द्रष्टे सर्वेतवे असदायुक्ताय सदा भासाय ते नमः नमो नमस्ते नमस्तेखिलकारणाय निष्कारणाय धुरकारणाय सर्वागमानाय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न चिदुष्मपाय क्षोभ विस्फूर्जित मानसाय नैष्कर्म्यभावेन विभर्जितागम स्वयम् प्रकाशाय नमस्करोमि मातृप्रपन्न पशुपाश विमोक्षणाय भूरिकरुणाय न मोदयाय स्वाश्येन सर्वतनु भृन्मनसि प्रतीप प्रत्य भगवते बृहते नमस्ते आमात्मजाप्त गृहवित्त जनेषु सत्यै दुष्प्रापणाय गुणसङ्ग विभर्जिताय मोक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते ईश्वराय धर्मकामार्थ विमोक्तिकामा भजन्त इष्टाम् गतिमाप्नुवन्ति किं चाशिशोराद्यपि देहमव्ययम् करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थम् वाञ्छन्ति एवै भगवत्प्रपन्ना अत्यद्भुतम् तच्चरितम् सुमङ्गलम् गायन्तानन्द समुद्रमग्नाः तमक्षरम् ब्रह्म परम् परिशम् अव्यक्तमाध्यात्मिकयोगम्यम् अहीन्द्रूक्ष्मूरम् अनन्तमाद्यम् यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूप विभेदेन फल्व्या च कलया कृताः यथा चिशोघ्ने सविदुर्गभस्तयो निर्यान्ति सम्यान्ति असकृत्स्वरोचिषः तथा यतोऽयम् गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीर सर्गाः स वै न देवासुरमत्यर्यन् न स्त्री न षण्ढो नपुमान्नजन्तुः नायम् गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामु या किम् अन्तर्बहिश्चा कृतये भयोन्या इच्छामि कालेन नयस्य विप्लव तस्यात्मलोकाभरणस्य मोक्षम् सोऽहम् विश्वस्य जम् विश्वम् अविश्वम् विश्ववेदसम् विश्वात्मानमजम् ब्रह्म प्रणतोऽस्त्री परम् परम् योगरन्ध्रित कर्माणो हृदि योग विभाविते योगिनोऽयम् प्रपश्यन्ति योगे शब्दम् नतोऽस्यमस्तुभ्यमसह्यवेद शक्तित्रयायखिल दीगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्त्मने नायम् वेद स्वमात्मानम् यच्चत्याहम् धियाहतम् तम् दुरत्यय माहात्म्यम् भगवन्तमिदोऽस्म्यहम् हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकम् पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन् निदम् यतश्चेतम् येनेदं यदिदम् स्वयम् योऽस्मात् च परस्तम् प्रपद्ये स्वयम् भुवम् यस्वात्मनीदम् निजमाय यापितम् क्वचित् विभातम् क्वचदत्तिरोहितम् अविध्यदृक्साक्षि भयम् तरीक्षते स आत्मूलो वधु मा परात्परः कालेन पञ्चत्वमितेषु कृत्नशु लोकेषु पालेषु च सर्गहेतुषु तमस्तदासीद्गहनम् गभीरम् यस्तस्य वारेभि विराजते विभुः न यस्य देवाऋषयः पदम् विदुर् जन्तुः पुनः को हृदि गन्तुमीरितुम् यथा न तस्याकृतिभिर्विचेष्टुरत्ययानुक्रमणः समावतु विदृक्षवो यस्य पदम् सुमङ्गलम् विमुक्तसङ्गामुनयः सुसाधवः चलन्त्यलोकप्रथमवृणम् च ना तथापि स्वमालयातान्य परेशाय ब्रह्मणे नन्दशक्योरुरूपाय नमः आश्चर्य कर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिनाम् विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विवश्चिता नमः कैवल्य नाथाय निर्वाण सुख संविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय न नमस्तुभ्यम् सर्वाध्यक्षाय साक्षिणे पुरुषायात्मूलाय मूलप्रकृतये मुला नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्यय हेतवे असदाच्छाययोक्ताय सदा भासाय ते नमः नमो नमस्ते नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमानाय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न चितुष्मपाय तक्षोभविस्फूर्जित मानसाय नैष्कर्म्यभावेन विमर्जितागम स्वयम् प्रकाशाय नमस्करोमि मातृप्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरिकरुणाय नमोलयाय स्वांश्येन सर्वदनु प्रत्यकृषे भगवते बृहते नमस्ते

ై భగవత్ ప్రపన్నా అత్యద్భుతం సుమంగళం బాయంద ఆనంద సముద్రమగ్నా తమక్షరం బ్రహ్మ పరం పరీశం అవ్యత్క యోగ గమ్యం అయింద్రియ సూక్ష్మమితి దూరం అనంత మాద్యం పరిపూర్ణమీడే య్రహ్మాదేవాచరా నామ రూప విభేదైన ఫలవ్యాచకల यथा चिशोघ्ने सविदुर्गभस्तयो निर्यान्ति सम्यान्ति असकृत्स्वरोतिषः तथा यतोऽयम् गुणसम्प्रवाहो बुद्धिर्मनः खालि शरीर सर्गाः स वै न देवासुरमर्त्यतिर्यन् न स्त्री न षण्ढो न पुमान्नजन्तुः नायम् गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चा कृतये भयोन्या इच्छामि कालेन दयस्य विप्लव तस्यात्मलोकाभरणस्य मोक्षम् सोऽहम् विश्वसृजम् अविश्वम् विश्ववेदसम् विश्वात्मानमजम् प्रणतोऽस्त्री परम् परम् योगरन्धित कर्माणो हृदि योग विभाविते योगिनोऽयम् प्रपश्यन्ति योगे शब्दम् नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्य वेग शक्तित्रयाय अखिल प्रपन्नपालाय दुरन्त शक्तये कदिन्द्रियाणाम् अनवाप्यवत्मने नायम् वेद स्वमात्मानम् यच्च त्यागम्धिया हतम् तम् दुरत्यय माहात्म्यम् भगवन्तमिदोऽस्म्यहम् हरे कृष्ण हरे कृष्ण कृष्ण कृष्णा हरे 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 राम हरे राम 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 हरे हरे गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकम् पुरुषायादिशायाभिधीमहि यस्मिन् यतश्चेदम् येन ये भुवम् यस्वात्मनीदम् निजमाय यापितम् क्वचिद् विभातम् क्वचिदत्तिरोहितम् अविद्वदृक्साक्ष्यु भयम् दरीष्यते स आत्ममूलो वधु मा परात्परः कालेन पञ्चत्वमितेषु कृष्णशु लोकेषु पालेषु च सर्गहेतुषु तमस्तदासीद्गहनम् गभीरम् यस्तस्य वारेभि विराजते विभुः न यस्य देवाऋषयः पदम् विदुर् जन्तुः पुनः कोर्हति गन्तुमीलितुम् यथा न तस्याकृतिभिर्विचेष्टुरत्ययानुक्रमणः समावतु दिवृक्षवो यस्य पदम् सुमङ्गलम् विमुक्त सङ्गाभुनयः सुसाधवः चलन्त्य भूतात्मभूतास्तु हृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्यय सम्भवाय स्वमाय तस्मै नमः परेशाय ब्रह्मणे नन्तशक्तये अरूपायोरूपाय नमः आश्चर्य नम, नम, नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिनाम् विधूराय मनसश्चेतसामपि सर्पेण प्रतिलभ्याय नैष्कर्म्येण विवश्चिता नमः कैवल्य निर्वाण सुख संविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यम् सर्वाध्यक्षाय साक्षिणे पुरुषायात्मूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे प्रत्यय हेतवे सदा भासाय नमः नमो नमस्तेखिल कारणाय निष्कारणाय अद्भुतकारणाय सर्वागमानाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्न चिदुष्मपाय तक्षोभविस्फूर्जित मानसाय नैष्कर्म्यभावेन विभर्जितागम स्वयं प्रकाशाय नमस्करोमि मातृप्रपन्न पशुपाश विमोक्षणाय भूरिकरुणाय नु बृन्वनसि प्रतीप प्रत्यमस्ते आमात्मजाप्त गृहवित्त जनेषु सत्यै दुष्प्रापणाय गुणसङ्ग विवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नमईश्वराय यम् धर्मकामार्थविमोक्तिकामा भजन्त इष्टाम् गतिमाप्नुवन्ति किं चाशिशोरात्यक्षणम् एकान्ति नो यस्य न कञ्चनार्थम् एवै भगवत्प्रपन्नाः अत्यद्भुतम् तच्चरितम् सुमङ्गलम् बालन्दानन्द समुद्रमग्नाः तमक्षरम् ब्रह्म परम्परेशम् अव्यक्तमाध्यात्मिकयोगम्यम् अहैन्द्रियम् सूक्ष्ममिवाति दूरम् अनन्तमाद्यम् परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन विभेदेन फल्व्या च कलया कृताः यथा चिशोग्ने निर्यान्ति सम्यान्ति असकृत्स्वरोचिषः हा। तथा यतोऽयम् गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीर स वैन देवासुरमत्यतिर्यन् न स्त्री न षण्ढो तपुमान्नजन्तुः नायम् गुणः कर्म रसन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामु या किम् अन्तर्बहिश्चा कृतये भयोन्या इच्छामि कालेन नयस्य विप्लव तस्यात्मलोकाभरणस्य मोक्षम् सोऽहम् विश्वसृजम् विश्वम् अविश्वम् विश्ववेदसम् विश्व विश्वात्मानमजम् ब्रह्म प्रणतोऽस्त्री परम् परम् योगरन्धित हृदि योग विभाविते योगिनोयम् प्रपश्यन्ति योगे शब्दम् नतोऽस्म्यहम् नमो नमस्तु शक्तित्रयायखिल प्रपन्नपालाय दुरन्त शक्तये कदिन्द्रियाणामनवाप्यवर्त्मने नायम् वेद स्वमात्मानम् यच्च त्याहम् धिया हतम् तम् दुरत्यय भगवन्तमिदोऽस्म्यहम् हरे कृष्ण हरे कृष्ण कृष्ण कृष्णा, कृष्णा, कृष्णा हरे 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 राम हरे राम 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 हरे हरे